केशाय हस्तोपेक्षागृहां हरि ओम ओम अपवित्रः पवित्रो वा सर्वावस्थां पुंडरीकाक्षं सर्वाभ्यन्तरशुचे पुंडरीकाक्ष पुनात् पुनात् पुंडरीकाक्ष पुनात् पुंडरीकाक्ष पुनात्। हरि ओम ओम पवित्रे दक्षकेयम पवित्री धारण विनियोग जाएगा ना। गंगा जल डाला है। ओम केशवाय नमः माधवाय नमः नारायणाय नमः हरिशानां मातृचरणकमलेभ्यो नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः ग्रामदेवताभ्यो नमः प्रधानदेवताभ्यो नमः सर्वेभ्यो देवेभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो नमः सर्वेभ्यो तीर्थेभ्यो नमः सिद्धिबुद्धिसहिताय शुक्र शनिरागेतमः सर्वे ग्रह शांतिग्रह सूर्याय नमः सूर्यस्थापयामि पूजामि छोड़िए। ओम सोमाय नमः सोमस्थापयामि पूजामि। ओम भौमाय नमः भौमस्थापयामि पूजामि। ओम बुधाय नमः बुधस्थापयामि पूजामि। ओम गुरुवे नमः सुरश्रेष्ठ कुमकुमाकाशोभितामयादिवेद्य परमेश्वरस्थानं समर्पयामि। फूल माल्यादेन सुगन्धेन माल्याद्यादेन मय प्रभो मया हितानि पुष्पाणि पूजार्थं प्रतिहितां पुष्पं पुष्पमालां समर्पयामि। श्री महागणाधिपतये नमः मंगलमूर्तये नमः नमः सिद्धिविनायक नमो नमः। दुर्वा सदा शिवाय नमः स्तोत्रं समर्पयामि। ओम गन्धपुष्पार्थं सम्पादितं मया गृहाण भगवन् देव भगवान् सम्मो प्रसन्नो भव वरदो भव सम्मो श्री गणेश। ओम पयः पृथिव्याम् अपमत लगा लीजिए। ओम पयः पृथिव्यां पयोषधि पयो दिव्यन्तरिक्षो पयोधा पयसस्य प्रदिश सन्तुमह्यं पयस्नानं समर्पयामि। कामधेनु समुद्भूतं सर्वे संयोनुपरं पयस्नानं समर्पयामि। स्वर्गस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। पंचामृत स्नानं पंचामृतं मया नीतं पयोदधे गतं चैव मधुशर्करां पंचामृत स्नानं समर्पयामि। पंचामृत स्नानान्ते शुद्धोदक स्नानं समर्पयामि। शुद्धोदक स्नानान्ते आचमनीयं जलं समर्पयामि। भक्ते श्री श्याम सदाशिवाय नमः। ओम मलयाचल संभूतं चन्दनेन विविधकं तं गोमाता विद्येतां भक्ते श्री श्याम सदाशिवाय नमः। गन्धोदकं स्नानं समर्पयामि। देव की जय। हाँ भाई ठीक बनेगी, कल डालते रहना, कम वो ना करना। ओम ओम गणानां त्वा गणपतिगुं भवामहे प्रियणां त्वा प्रियपतिगुं भवामहे निधिनां त्वा निधिगुं भवामहे हरि ओम ओम भूर्भुवस्सुः नमस्ते रुद्रमुन्निवतोतशिवे नमः वायुभूते नमः या ते रुद्र शिवा तनूर्घोरा पापकार्षि शांत। अबे तुम गए जब क्या गए? हाँ अभी अभी तो मैंने गया आप ये हो गए ना उधर बैठे होते इसको लिया गए थे पूरा। एक बार डाल दीजिए तो थोड़ा रहेगा। संगाजी बना रही मुझे इसमें कहीं तो बनी नहीं बन गई। मैं जब आई बन गई थी। बड़े बाबा रुको, आंटी स्टूल दो बैठे हो, स्टूल पंडित जी को नहीं आज जाओ आज सवेरे। मैं जब आई तो ठीक है सब ठीक है। और का दे भीतर का दे दो काम करे बाहर दे हमको ऊपर छुट्टी हो गई थी घर वाली थी। ओम अरे आंटी निकल गया। फिर मैं सोची तैयारी हो गई, तैयारी हो जाता बुला मानो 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 देवी मोदमादरम मानवी रुद्रिक मानसो वेदन मानो नमो बिल्वने च कविने च नमो ब्रह्मणे च ब्रह्मणे च नमो सुताय च सुसेनाय च नमो सुप्रियाय च प्राणाय च। नमो देवतमे च जय नमो सिंहवे च कृष्णाय च नमो कृष्णाय च कृष्णाय च नमो स्वायुधाय च धनमे च नमो शुद्ध्याय च पन्ध्याय च नमो पाठाय च नित्याय च नमो कुल्याय च सरस्वत्याय च नमो नन्दाय च वसन्त्याय च नमो गोप्याय च चाट्याय च नमो उच्चाय च सारथ्याय च नमो मध्यमाय च गुरुवाय च नमो प्रदाय च नमो वज्राय च वस्याय च नमो तुभ्याय कृष्णाय च नमो हृदयाय च निवेशभव्याय च नमो कात्याय च गणस्ताय च नमो सुष्याय च हृदयाय च नमो पुंसव्याय च रजस्याय च नमो रुद्राय च या ते रुद्र शिवा तनो शिव विश्वावेदे शिवा। आप जैसे निकले मैं आ गया। थोड़े ही तो बने शंकर जी, कौन ज्यादा है बने बस। और तो यहाँ तो हम तो सोचते रहे पूरा थाली भर के बनाने का। तो बन तो जाते, हम तो घर बैठे रहे, हम का कर को बुलाओ ने। गुरु शंकर भगवान की जय। महादेव की जय। का लगाई आज गए फूल टोर भी नहीं 16 हर सोमवार को 16 लो जाओ 2 सोमवार से। नौ भीषण भीषम त्रिगुणम देवतामयं विकर्णया दत्तं लगा दिया, हल्दी लगा दी। नौ भीषण भीषम त्रिगुणम देवतामयं लक्ष्मी ओम चंदनम महत् श्रीखंड चंद्रम दिव्यम अच्छा, 4 बजे उठी जरा। सुरश्रेष्ठम चंदनम प्रहिताम चंद्रालेखम शोभयामि श्री सदाशिवाय। माल्यात्यादीन भय प्रभो मया हितानि पूजार्थं पुष्पाञ्जलिं समर्पयामि। भक्ति श्री श्याम सदाशिवाय नमः। महामृत्युंजयाय नमः। नीलकंठाय नमः। बेलपत्ती चढ़ा, सबको चढ़ा, हाँ पर चढ़ा, घर वाले पर चढ़ा, बाहर वाले रेयांश को बुला ले, चढ़ा। नहीं मतलब है भगवान के। सबको रेयांश चढ़ा लो, तुम भी चढ़ा लो, शोभा की बात। तुम भी चढ़ा लो, सब चढ़ा लो, एक एक करके। हाँ, एक एक करके चढ़ाएंगे तो ज्यादा ओम नमः शिवाय बोलते हुए नमः शिवाय बोलो, ओम नमः शिवाय, नमः शिवाय बोल बोल के हैं। ओम नमः शिवाय। जाओ वहीं पे। आंटी आप चढ़ा लो। महादानं उनको गिनती बतानी पड़ती, चढ़ाओ 3 3। रामदेवाय नमः। नीलकंठाय नमः। द्रव्याणि समर्पयामि। ॐ युवं तमिन्द्र पर्वता पुरोयुधाय नः प्रेतनाथः समिधः वज्रेण तदिमिदं दूरे तज्वागन्धवेणं वज्रमाणिक्य वैदूर्य मुक्ता काव्या आई, काव्या। पुष्पराग समायो हे भाई। सर्वपापहरं भस्म दिव्यज्योतिषमाप्रभा सर्वक्षेमकरं पुण्यं विहाड परमेश्वरः। संगे लो बनाते हो जाके दादी वाले का लो आ लिया। ॐ नमो बिल्वे च कविने च नमो बिल्वे च कविने सत्ता। 8 दिन हो गया। कहाँ ले कहाँ आप कहाँ को आ रहा है? वही पीछे तो है मंदिर जैसे पीछे के बाद। ॐ त्वदीयं वस्तु गोविन्द तुभ्यमेव समर्पय सर्करा खड्गद्यानि दधितीर्थां च आहारं भक्ष्यभोजं च नैवेद्यं नैवेद्यां च आत्मनीयं जलसव्यामि मुखे पानीयं जलसव्यामि प्रापोषणम्। श्रीखण्डचन्द्रं दिव्यं गन्धारं सुमनोहरं वन्दे हिमालयाचादीन वै प्रभो मया हिताय पुष्पाणि पूजार्थं कृतं पुष्पं पुष्पाणां समर्पयामि। स्वाहा इदमिन्द्राय नमः। ॐ अग्ने स्वाहा इदमग्ने नमः। ॐ सोमाय स्वाहा इदं सोमाय नमः। ॐ भू स्वाहा इदं वायवे नमः। ॐ भुव स्वाहा इदं सूर्याय नमः। चलिए हवन से कीजिए। भ्यो नमः स्वाहा। राम देवता भ्यो नमः स्वाहा। वास देवता भ्यो नमः स्वाहा। कुल देवता भ्यो नमः स्वाहा। सर्वेभ्यो देवेभ्यो नमः स्वाहा। सर्वेभ्यो और चढ़े मेवा भोग लगे संत करे सेवा लड्डू कर त्वमेव शरणं मम देव देवा। गुरुर्ब्रह्मा गुरुर् माता पार्वती की जय। आरती आरती। कृष्ण कृष्ण।